श्री अक्रूरकृता श्रीकृष्णस्तुतिः दृष्ट्वा तस्मिन् जले देवं विस्मयं परमं ययौ तुष्टावातयदुश्रेष्ठो हरिं सर्वगमीश्वरम्। अक्रूर उवाच कालात्मने नमस्तुभ्यमनादिनिधनाय च अव्यक्ताय नमस्तुभ्यमविकाराय ते नमः। भूतभर्त्रे नमस्तुभ्यं भूतव्याघ्र नमो नमः। नमस्ते सर्वभूतानां नियन्त्रे परमात्मने विकाराय विकाराय प्रत्यक्ष पुरुषाय च गुणभर्त्रे नमस्तुभ्यं नियमाय नमो नमः। देशकालादिनिर्भेद रहिताय परात्मने अनन्ताय नमस्तुभ्यमच्युताय नमो नमः। गोविन्दाय नमस्तुभ्यं त्रयीनाथाय शाङ्गिणे नारायणाय विश्वाय वासुदेवाय ते नमः। विष्णवे पुरुरूपाय शाश्वताय नमो नमः। पद्मनेत्राय नित्याय शङ्खचक्रधराय च उद्यत्कोटिरवे प्रख्य भूषणाञ्चितवर्चसे हरये सर्वलोकानामीश्वराय नमो नमः। सवित्रे सर्वजगतां बीजाय परमात्मने संकर्षणाय कृष्णाय प्रद्युम्नाय नमो नमः। अनिरुद्धाय दात्रे च विदात्रे विश्वयोनये सहस्रमूर्तये तुभ्यं बहुमूर्धाङ्घ्रि बाहवे। सहस्रनाम्ने नित्याय पुरुषाय नमो नमः। नमस्ते नागपर्यङ्क शायिने सौम्यरूपिणे केशवाय नमस्तुभ्यं पीतवस्त्रधराय च लक्ष्मी घनकुचाश्लेष विमर्दोज्ज्वलवर्चसे श्रीधराय नमस्तुभ्यं शेषायानन्तरूपिणे। ईश्वर उवाच स्नानकाले पठेद्यस्तु देवं ध्यायन् सनातनम् इमं स्तवं नरो भक्त्या महद्भिर्मुच्यते यगैः। सर्वतीर्थफलं प्राप्य विष्णुसायुज्यमाप्नुयात्। एवमन्तर्जले देवं स्तुत्वा भागवतोत्तमः अर्चयामास सजलैः कुसुमैश्च सुगन्धिभिः। कृतकृत्यस्तदाक्रूरो निर्गत्य यमुनाजलात्। इति श्रीपद्मपुराणे अक्रूरकृता श्रीकृष्णस्तुतिः।